गजानन बदमाग गजानन महर्शं अनेकतंत तं भक्ता उपासस्म श्रीमहागणपत नम गु सर्वोकानाषजयोगिना हृदय सर्विद्याणाममूर्त नम अस्मदुरचरणाभ्या श्रुति स्मृतिपुराणा आलम करमी भगवत्दशंकशंक्रीगुभ्यो नम दशकम् कंसमोक्षम् प्रातःपति वचसा प्रस्तुते मल्लतूर्ये सङ्गे राज्यं च मञ्जान् अभिययुषिधते नन्दगोपेऽपिहरण्यम् कंसे सौधादिरूढे त्वमपि हसकपलः सावनो पश्चारु वेक्षा वेक्षो रंगद्वारम ततो गुहू कुपित कुवलया वीटना घावलीडं वाकृष्टा देहि मार्गात् कृतनिति वचसा निष्टुरकृत बुद्धेहे अंपष्टस्य प्रणोदात् अधिक जलजुश जावजुषा अस्तिना गृह्यमानह केली मुक्तोत गोपी कुच कुच उच कलश चिरस पर्टिनम कुंभमस्य याहर्त्याली यदास्वम चरण भुवि पुनर निर्गदो तो वल्गुश वल्गुहासी हस्त प्राज्ञोप्यक वकम जो जटिति मुनिजन सेवता वंदजेन्द्रम

कृत्नानां तन्दमंसे नुतमदहलिना <coughs> लङ्कमङ्काविशन्तं त्वा मङ्गल्याङ्गपङ्के अभसः कृतविमनो लोचनाभीक्ष्य लोकाः अंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्येक्षणाः स्मसति वय वेति सर्वे शशंसू पूर्णं ब्रह्मैव साक्षात् निरवति परमानन्दचान्द्रप्रकाशम् गोपेषु त्वम् व्यासलाली व्यासलासी, न खलु बहुजनैः तावता वेदितो भूः पृष्ट्वा

क्षमाणे ददानी चामूरं तं करोत् विकलदशम् पिष्टो भूमुष्टिकोऽपि कृतमतहलिनाम् नष्टशिष्टैर्दधावे हंस संवार्यधूर्यम् कलमधिरविदन् कार्यमार्यन्तुंस्तान् आहन्तम् व्याप्त मूर्ते तव च समशिष दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिट इव गिरिं मञ्जमञ्जन्नुदंजत् कद्गव्यसंग्रहमपि च पठात् प्रा, प्राग्रही रौद्रसेणीम् सद्यो निष्पिष्ट सन्ति भुवि नरपतिम तस्योपरिष्टात्

நமஸ்தேக்கம் எழுபத்தி அஞ்சு கம்சவத்த प्रातः संत्रस्त भोजक्षितिपतिवस च प्रस्तुते मल्लतूर्ये सङ्गे राज्ञ्यं च मञ्जान् अपि ययुषिकते नन्दकोप्यपि त्वं से सौतातिरूटे त्वम् अपि सकसफलः सानुकच्चारुवेषो रङ्गत्वारं कतापुः कुपितकुवलया पीटनाका पापिष्टापेकिमार्कात् प्रतमिति वसचा निश्टूर कृत्त बुट्टे हे अंबस्तस्य प्रणोदात् अतिक जवजुषा अस्ति ना कृत्यमानः केली मुक्तो तकोपि कुचकलश चिरस्पर्तिनं कुंभमस्य व्याहत आ, व्याहत याली यतास्त्वं चरण पुवि पुनर्निर्गतो वल्कु आसी अस्त प्राप्योप्यकम्यो जटिति मुनिजनैः एव तावन्क चेंत्रम ீட்நாபூமௌ புனர்ப்பதத்தமிரேபித்தம் ராதி காஹே தந்தமம் யுத்தமத்திநங்கர் அப்தமனோலோ चना वीक्ष्य लोकाः अंहोदन्यो नु नन्दो न कि न कि पशुपालङ्गना नो यशोता नो नो धन्येश च जगतिव्यम् एवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षान् निरवति परमानन्द गोपेषु त्वं व्यालासिः न कलुपकुजनैः तावता वेतितोपुः दृष्ट्वा दात्वां तते तम् प्रथमम् उपकते पुण्यकाले जनौकाः पूर्णानन्दाविपाः सरसम् अभि स्मृतानि चानूरो ीरः ततनुपकिरा मुष्टिको मुष्टिशाली त्वां रामाञ्जापि पेते झटिति मिथो मुष्टिपादात्रिरुक्षम् उत्पातापातनाकर्षणविवितरणा आसतां दत्र चित्रम् मृत्यो प्राकेव मल्लप्रभुरकमदयम् पूरिशो बन्ध मोक्षान् आतिकष्टं कुमारौ मल्ल मल्लवीरौ कटोरौ न द्रक्ष्यामो व्रजासं ऋतमिति जने पाक्षमाने ततानीं चानूरं तं विकलसतुसुं भोतयाम् आसुतोऽर्व्यां पिष्टोपोन्मुष्टिकोऽपि दृतमतहलिना नस्तशिष्टैर्ततावे त्वंसस्सं वार्यतूर्यम् कलमतिर तिरवितन कार्य मरियामृता आगंतु व्याप्त मूर्ते तव चम शिशु दूर मुत्सारा पृष्ठक्ति पिस्व कव कि मंजमंज नुदंज गड्गव्याग्रह सत्यो निस्पिष्टसन्तिं कुविनरपतिम् आपाद्य तस्योपरिष्टात् वैयापात्येतैव त्वतु परिपतिता नाकिनां पुष्पवृष्टिः किं किं क्रूमस्ततानि सततम् अपि भिया त्वत्कथात्मा सभेजे सायुज्यं त्वदोता परमपरमियं वासनाकालनेमेहे दत्प्रातॄन् अष्टपिष्ट्वा त्रृतम् अथ पितरौ सन्ननमन् नुक्रसेनम् कृत्वा राजानम् उच्चैः यत् कुलम् अखिलं मोदयन् कामतानैः भक्तानाम् उत्तमं चो त्वं हमरकुरोर् आप्तनीतिं स कायं लत्वा तुष्टो न कर्यां पवनपुरपतेरुन्दिमे सर्वलोकान् सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्दा